कदम्बं ना स्वागतं नागलोसी नागलूसि श्री गणेशाय नमः श्रीसरस्वत्यै नमः सरस्वती श्री गुरु दत्तात्रेयाय नमः दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे सनोवतु दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मतृगामीसनोवतु शरणागतदीनार्ता परित्राणपरायणं नारायणं विभुं वन्दे स्मतृगामी सनोवतु सर्वानर्दहरं देवं सर्वमङ्गलमङ्गलम् सर्वक्लेशहरं वन्दे स्मतृगामी सनोवतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मतृगामी सनोवतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः च तापप्रशमनं वन्दे स्मतृगामी सनोवतु सर्वरोगप्रशमनं सर्वपीडानिवारणं विपदुद्धरणं वन्दे स्मर्तृगामी सनोवतु जन्मसंसारबन्धग्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मर्तृगामी सनोवतु जयलाभय सः कामा धातुर्दत्तस्यस्तवं भोगमोक्षप्रदस्येमं प्रपटे सकृति भवेत् नमस्ते भगवन्देवा दत्तात्रेयजगत्प्रभो सर्वबाधाप्रसमनं गुरु शान्तिं प्रयच्छ मे नमस्ते भगवन्देवा दत्तात्रेयजगत्प्रभो सर्वरोगप्रशमनं गुरु शान्तिं प्रयच्छ मे अनसूयसुतश्रीसा जनपातकनाशना दिगम्बरनमो नित्यं तुभ्यं मे वरदो भव విద్వత్సమవిమ్యం ఆగతాంకని భిన్నజిహ్వం బుధన్ చక్రే శ్రీదత్త శరణం ధన్యవాదములు.